अद्य प्रभृति राजधान्यां नवदिल्ल्याम् अन्तरिक्षप्रौद्योगिक्याः विमानानां च विषये द्विदिनात्मकम् अन्ताराष्ट्रियसम्मेलनम् आरभते। उद्घाटनमेतस्य कुर्यात् राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य। विशेषज्ञान् वैज्ञानिकान् च समेत्य नवोद्यमसंस्थानां सहस्रशः प्रतिनिधयः अत्र कुर्युः सहभागिताम्। वैश्विक दक्षिणम् इति वैश्विकविषयेषु महदुत्तरदायित्वं ग्रहीतुं सज्जम् इति प्रतिपादितवान् प्रधानमन्त्री। असौ अभाणीत् यत् विश्वार्थं बृहन् सन्देशः एषः यत् वर्षावधौ एव ग्लोबल साउथ इत्यस्य शिखरसम्मेलनद्वयस्य आयोजनम् अथ तत्र देशानां बृहती सहभागिता च जाता इति। अद्य पुनः भाजपा कांग्रेस दलयोः बलं राजस्थाने निर्वाचनसङ्गरे दृश्येत। प्रधानमन्त्री नरेन्द्र मोदी भरतपुरे नागौरे च जनसभे सम्बोधयेत्। अथ मल्लिकार्जुन खड़गे इत्यसौ अपि भरतपुरस्य अनन्तरं खैरथलस्थले कुर्यात् स्वदलप्रचारम्। जेपी नड्डा जोधपुरे जैसलमेरे च कुर्यात् भाजपा इत्येतत् दलीयं प्रचारम्। तेलंगाना राज्ये अद्य भाजपा संकल्पपत्रख्यापनम्। अमित शाह वारंगल नालगोंडा हैदराबाद नगरेषु अथ केसीआर ओवैसी इत्येतौ च अनेकत्र कुर्याताम् अनेक जनसभाः। राहुल गांधी अपि प्रचारकार्यं करोति तीव्रतरम्। इस्राएल देशीयाम् अनुमतिं प्राप्य प्रथमः इन्धनसङ्ग्रहः मिस्रदेशात् गाजा क्षेत्रं प्रापितः। संयुक्तराज्य अमेरिका पक्षतः उक्तम् अभवत् यत् इन्धनापूर्तिः एषा नियमितरूपेण बृहन्मात्रायां च नैरन्तर्येण भवितुमर्हम् इति। भारतस्य टेनिस् क्रीडकः रोहन बोपन्ना इत्यसौ सृष्टवान् अभिनवम् इतिहासम्। एटीपी इत्येतस्याः प्रतियोगितायाः उपान्त्यचक्रे प्राप्तप्रवेशेषु क्रीडकेषु वरिष्ठः क्रीडकः संवृत्तः असौ। तेन स्वसहयोगिना मैथ्यू एब्डन् इत्येतेन सह पुरुषयुगलस्पर्धायाः अन्तिमचतुष्के प्राप्तः प्रवेशः अत्र। अथ सूर्यषष्ठीपर्वणः वैभवं देशे प्रायः सर्वत्र आलक्ष्यते। अद्य पर्वणः एतस्य द्वितीयः दिवसः। 37 जलरहितोपवासस्य आरम्भः रात्रौ खडना इत्येतस्य प्रसादस्य ग्रहणेन सहैव अद्य। अभिवादे, अहमस्मै नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य ऐषमः 47-अधिक-2000तमे वर्षे अन्तरिक्षप्रौद्योगिकी विमानन विषये आयोजयिष्यमाणे अन्ताराष्ट्रियसम्मेलनस्य प्रदर्शिन्याः च उद्घाटनं कुर्यात्। नवदिल्लीस्थिते यशोभूम्याः सम्मेलनकेन्द्रे एष कार्यक्रमः एरोनॉटिकल सोसाइटी ऑफ इंडिया इत्यस्य उत्कृष्टतायाः 75-वर्षपूर्त्यवसरे आयोज्यते। कार्यक्रमस्य उद्घाटनसत्रावधौ भारतस्य अन्तरिक्षप्रौद्योगिकी विमाननक्षेत्रस्य यात्रायाः 75 वर्षाणां सारसङ्ग्रहेण सह लक्ष्यवृत्तस्य विमोचनमपि भविष्यति। एतस्मिन् कार्यक्रमे गणमान्यान् अन्ताराष्ट्रियविशेषज्ञान् वैज्ञानिकान् उद्योगपतीन् शिक्षाविदः नवोद्यमिनः विद्यार्थिनः च समेत्य प्रायः 1,500 प्रतिनिधयः भागग्रहणं कुर्वन्ति। सम्मेलनस्य एतस्य विभिन्नसत्रेषु अनेकसङ्घटनानां विभागानां च प्रमुखाः महत्त्वपूर्णविषयेषु स्वविचारान् प्रस्तोष्यन्ति। द्वितीय वैश्विक दक्षिण स्वराख्यस्य शिखरसम्मेलनस्य समापनवक्तव्ये प्रधानमन्त्री नरेन्द्र मोदी सर्वेभ्यः कृतज्ञतां प्रकटितवान्। प्रधानमन्त्रिणा एतस्य सम्मेलनस्य 10 सत्रीय महत्त्वपूर्णविषयेषु चर्चाः बहुमूल्याः वर्णिताः। तेन शिखरसम्मेलनस्य 10 प्रमुखाः संविभक्ताः प्राथमिकताः परिगणिताः। एताः प्राथमिकताः आगामिकाले पारस्परिकसहयोगस्य मार्गं प्रशस्तं करिष्यन्ति इति प्रधानमन्त्री प्रतिपादितवान्। प्रधानमन्त्री नरेन्द्र मोदी वन फ्यूचर इत्यस्य अर्थात् एक भविष्यस्य दिशि युगपत् कार्यसम्पादनम् आद्य प्राथमिकतां निरूपितवान्। हम सभी वन फ्यूचर की दिशा में सबका साथ, सबका विकास, सबका विश्वास और सबका प्रयास की भावना से काम करेंगे। ये प्रयास करेंगे कि ग्लोबल साउथ में जहां मानवता का 2/3 हिस्सा रहता है, कोई भी पीछे न छूटे। हम प्रयास करेंगे कि नॉर्थ साउथ और पूर्व पश्चिम की दूरियां कम हो। हम अपना भविष्य खुद बनाएंगे। हम अपना भाग्य खुद तय करेंगे।
प्रधानमंत्री पर्यावरण संरक्षणार्थम् अपेक्षितं प्रतिबद्धता विषयमपि स्पष्टीकृतवान्। सः पर्यावरण न्याय संविभक्त दायित्व संविभक्त क्षमते इत्यादीनां तत्त्वानां जलवायुविषयाय आवश्यकत्वम् अधिकम् इति प्रतिपादितवान्। तेन उक्तं यत् वैश्विकदक्षिणवर्तिदेशाः ऋणजाले न भवेयुः आबद्धाः, यतः कस्यापि देशस्य सार्वभौमिकता एतेन तु दुर्बलायते इति। डेवलपमेंट फाइनेंस के लिए हम कंसल्टेटिव डिमांड ड्रिवन और पीपल सेंट्रिक प्रयासों को प्राथमिकता देते हैं। ये अनिवार्य है कि ग्लोबल साउथ के देश डेट ट्रैप में न फंसे, किसी भी देश की संप्रभुता कमजोर न हो। आतंकवादस्य अतिवादस्य च विरुद्धम् अपेक्षित पारस्परिक सहयोग संवर्धनमपि प्रधानमंत्री सर्वसाधारण प्राथमिकतारूपेण वर्णितवान्। हम आतंकवाद और उग्रवाद के खिलाफ अपने सहयोग को मजबूत करेंगे। अपने साइबर स्पेस को सुरक्षित रखते हुए हम आतंकियों द्वारा नई टेक्नोलॉजी के दुरुपयोग को रोकने के लिए भी डटकर प्रयास करेंगे। साम्प्रतं वार्ता निर्वाचनसङ्गरस्य। प्रधानमन्त्री नरेन्द्र मोदी अद्य पुनः एकवारं राजस्थाने निर्वाचनप्रचारार्थं गच्छेत्। अद्य तस्य जनसभाद्वयं तत्र भवेत्। भाजपादलेन विजयसङ्कल्पसभा नाम्ना जनसभा इत्यस्याः आख्या घोषिता अस्ति। आदौ भरतपुरे प्रधानमन्त्री भाजपादलपक्षतः प्रचारं कुर्यात्, ततः च नागौरस्य खरनालस्थिते वीरतेजाजी मन्दिरे असौ दर्शनार्थं पूजनार्थं च गच्छेत्। ततः च नागौरे एव द्वितीया अन्तिमा च तदीया विजयसङ्कल्पसभा भवेत्। भाजपादलाध्यक्षः जेपी नड्डाः अपि अद्य राजस्थानस्य जोधपुरे जैसलमेरे च जनसभां कुर्यात्। उत्तरप्रदेशस्य मुख्यमन्त्री योगी आदित्यनाथः अद्य जोधपुरे निर्वाचनसभाः विदध्यात्। योगी अत्र जनपदस्य विधानसभाक्षेत्रेषु मार्गयात्राः, जनसभाः, जनता संवादं च साधयेत्। तत्र अद्य भरतपुरे एव कांग्रेसदलाध्यक्षः मल्लिकार्जुन खड़गे निर्वाचनयात्रायाम् अस्ति। खड़गे अत्र भरतपुरजनपदे अलवरस्य तिजारा इत्यत्र च निर्वाचनसभे सम्बोधयेत्। तत्रैव मुख्यमन्त्री अशोक गहलोतः अनारतं लघु लघु प्रदर्शनयात्राः करोति। एतदतिरिक्तम् अलवर जनपदस्य बानसूरे, दौसा जनपदस्य बांदीकुई क्षेत्रे बीएसपी दलस्य अध्यक्षा मायावती सभां कुर्यात्। तत्रैव गंगापुरे राष्ट्रियलोकतान्त्रिकदलस्य हनुमान बेनीवालः स्वदलाय प्रचारं कुर्यात्। ह्यः तावत् मध्यप्रदेश विधानसभायाः छत्तीसगढ़ विधानसभायाः च कृते मतदानम् अनुष्ठितम् अभवत्। मध्यप्रदेशे 63,200 आसनेषु, छत्तीसगढ़े च 70 विधानसभासनेषु मतदानं सम्पन्नतां गतम्। मध्यप्रदेशस्य भिण्ड, मुरैना, इन्दौर इत्येतानि नगराणि विहाय सर्वत्र मतदानं शान्तिपूर्णरीत्या अभवत्। मध्यप्रदेशे 76% छत्तीसगढ़े च अभिनववृत्तानुसारं 75% मतदानम् अभवत्। ध्येयास्पदमस्ति यत् मतदानानन्तरं निर्वाचनदले नक्सलाक्रमणम् अभवत्। तत्र विस्फोटे एकः केन्द्रीयारक्षितारक्षिबलस्य सैनिकः हुतिङ्गतः इति सूच्यते। सूचनानुसारं तावत् ईवीएम इति यन्त्रं सुरक्षितमेव अस्ति इति। विदेशसचिवः विनय क्वात्रा इत्येषः वैश्विकदक्षिणस्वराख्यस्य शिखरसम्मेलनस्य द्वितीयक्रमं सर्वेषां विश्वासः समेषां विकासः इत्येतस्य विषयस्य सन्दर्भे विशदितवान्। तेन उक्तं यत् एषः मन्त्रः अनिवार्यतः भारतस्य वसुधैव कुटुम्बकम् इत्यस्य दर्शनमेव प्रतिबिम्बयति इति। The Global South Center of Excellence will work as a think tank, will also work as a repository of knowledge and development initiatives in order to interface with the Global South and seek out ways for forging stronger collaboration with its counterparts in the Global South countries, essentially ensuring that how our capacities and other capacities of Global South can be exchanged among the countries of the Global South. विदेशसचिवः अवदत् यत् वैश्विकदक्षिणोत्कृष्टताकेन्द्रं वैश्विकदक्षिणवर्तिदेशैः सह सम्मिल्य उपायानाम् अन्वेषणाय, शक्तिसमन्वितसहयोगस्य निर्माणाय च ज्ञानस्य अथ विकासस्य उपक्रमाणां चिन्तनसमूहरूपेण कार्यं करिष्यति इति।
The Global South Center of Excellence will work as a think tank, will also work as a repository of knowledge and development initiatives in order to interface with the Global South and seek out ways for forging stronger collaboration with its counterparts in the Global South countries, essentially ensuring that how our capacities and other capacities of Global South can be exchanged among the countries of the Global South. श्वस्तनस्य विश्व शौचालय दिवसस्य पूर्वं केन्द्रीयमन्त्री हरदीप सिंह पुरी उक्तवान् यत् 14-2020 वर्षे प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे प्रशासनस्य सङ्घटनात् पश्चात् देशस्य बहिःशौचस्वभावः व्यपगतः करणीयः इत्येतत् लक्ष्यम् अस्माभिः साधितप्रायम् इति। आज वर्ल्ड टॉयलेट डे को जब हम देखते हैं तो इसका जो इम्पैक्ट है, आपने माननीय प्रधानमंत्री जी ने जब शौचालय बनवाने शुरू किए, जो कम्युनिटी पब्लिक टॉयलेट से जो हमारा टारगेट था उसे 110-130% ज़्यादा बन गए। दूसरा, इसमें जो हमारी नारी शक्ति के लिए, महिला सशक्तिकरण के लिए इससे जो लाभ हुआ है, फॉर इंस्टेंस शौचालय बनाने से सबसे पहला मैं समझता हूँ, और मेरी भी 2 बेटियां हैं, जो डिग्निटी ऑफ द गर्ल चाइल्ड का होता है, दैट इज द मोस्ट इंपॉर्टेंट पार्ट। ह्यः मालेनगरस्य रिपब्लिक स्क्वेयर इत्यत्र अर्थात् गणतन्त्रीये चतुष्कोणे डॉक्टर मोहम्मद मुइज्जू इत्यसौ मालदीवस्य 8म राष्ट्रपतिरूपेण शपथं गृहीतवान्। मालदीवस्य मुख्यन्यायाधीशः अहमद मुथासिम अदनान इत्यसौ मुइज्जू इत्येतस्मै पदस्य गोपनीयतायाः च शपथवचनजातं दापितवान्। हुसैन मोहम्मद लतीफ इत्यसौ अपि मालदीवस्य उपराष्ट्रपतिरूपेण शपथं स्वीकृतवान्। भारतपक्षतः शपथग्रहणसमारोहे केन्द्रीयमन्त्री किरेन रिजिजुः उपस्थितः अभवत्। एतदतिरिक्तं विश्वस्य अनेके नेतारः अपि एतस्मिन् शपथग्रहणे उपस्थिताः जाताः। मालदीव यात्रायां भारतस्य पृथ्वी विज्ञानमन्त्री किरेन रिजिजुः ग्रेटर माले कनेक्टिविटी प्रोजेक्ट इत्येतस्याः परियोजनायाः प्रगतेः अवलोकनं कृतवान्। एषा परियोजना भारतप्रशासनस्य प्रदत्तेन ऋणेन जायते। ऐषमः अगस्तमासे एव प्रधानमन्त्री नरेन्द्रमोदी अथ तात्कालिकः मालदीवस्य राष्ट्रपतिः इब्राहिम मोहम्मद सोलिह इत्यसौ च परियोजनामेताम् आरब्धवन्तौ। भारतेन मालदीवाय 100 मिलियन मितस्य $अमेरिकीय संमितराशेः अनुदानेन माले सम्पर्कपरा परियोजना निर्मीयते। रक्षा पर्यटन राज्यमन्त्री अजय भट्टः दुबई वायुप्रदर्शन्यै दुबई नगरे अस्ति। तेन सह रक्षाक्षेत्रस्य वरिष्ठाधिकारिणां विशेषज्ञानां च एकं प्रतिनिधिमण्डलमपि अस्ति। रक्षाक्षेत्रस्य 5 सार्वजनिकसमवायाः हिन्दुस्तान एरोनॉटिक्स लिमिटेड, भारत डायनामिक्स लिमिटेड, मिश्रधातु निगम मिधानी, रक्षानुसन्धान विकास संघटनं, भारत इलेक्ट्रॉनिक्स लिमिटेड इत्येते अपि एतस्मिन् आयोजने भागं गृह्णन्ति। यात्रावधौ रक्षाराज्यमन्त्री अजय भट्टः दुबई वायुप्रदर्शन्यां स्वीयसंयुक्तारबामीरातस्य समकक्षं रक्षाप्रकरणराज्यमन्त्रिणं मोहम्मद अल बावर्दी इत्येतं सम्मिलितवान्। 9 साल के कार्यकाल में 5 बार यूएई आ चुके हैं और राष्ट्रपति यूएई मोहम्मद बिन जायद साहब 3 बार आ चुके हैं। ये हमारी दोस्ती का एक बहुत अच्छा नमूना है। 35 साल तक कोई भी यूएई में नहीं आया। 35 साल के बाद माननीय प्रधानमंत्री जी यहाँ आए और उसका बहुत अच्छा लाभ भी हो रहा है दोनों देशों को और दोस्ती भी पक्की होते जा रही है। और सबसे बड़ी बात मुझे ये अच्छी लगी है कि लगभग 26 एकड़ ज़मीन यहाँ पर मंदिर बनाने के लिए यहाँ की सरकार ने दिया है और राष्ट्रपति साहब ने दिया है। ये हमारी दोस्ती का एक अटूट और लंबे समय तक चलने वाली दोस्ती का नमूना है। सूर्यषष्ठी पर्वणः वैभवं देशे प्रायः सर्वत्र सम्प्रसृतम् आलक्ष्यते। अद्य पर्वणः एतस्य 2यः दिवसः अस्ति। 36-मितहोरावधिकस्य जलरहितोपवासस्य आरम्भः रात्रौ खडना इत्येतस्य प्रसादस्य ग्रहणेन सहैव अद्य जायते।
तावत् एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।